अग्नेस्तुतिः देवैः कृता सौरपुराणे देवा ऊचुः जलबेरो जलोत्पन्ना जला जल जले चरा जलजामलपत्राक्ष यज्ञदेवाहुताशना कृष्णकेतो कृष्णवर्त्मन् स्वर्गमार्ग प्रदर्शक यज्ञाहुते हुताहार यज्ञाहार हराकृते पूर्णगर्भ गवां गर्भ जय देव महाशन तमोहर महाहार स्वाहा भर्तर्नमोऽस्तु ते। हव्यवाहन सप्तार्चे चित्रभारो महायुते अनलाग्ने यज्ञमुख जय पावक सर्वग विभावसो महाभाग वेद भाषार्थ भाषण कृशानो ऋतु संभार प्रिय विश्व प्रभावना सागरम्भो घृतं देव त्वमस्वमुख संशिता पिबश्चैवोद्गिरंश्चैव न तृप्ते मदि गच्छति त्वं वाक्येष्वनुवाक्येषु निषत्सुपनिषत्सु च ब्राह्मणा ब्रह्मयोनिं त्वां स्तुवन्ते त्वत्परायणः तुभ्यं कृत्वा नमो विप्रः स्वकर्मविहितां गतिं ब्रह्मेन्द्र विष्णुरुद्राणां लोकान् सम्प्राप्नुवन्ति च त्वमन्तः सर्वभूतानां भुक्तं भोक्ता जगत्पते पचसे पचतां श्रेष्ठ त्रिलोकान् संशयिष्यसि साक्षी लोकत्रयस्यास्य त्वया तुल्यो न विद्यते शरणं भव देवानां विश्वत्रय महेश्वर इत्येवं स्तूयमानोऽसावुत्थाय ज्वलनस्तदा देवान् प्रदक्षिणे कृत्य ययो शम्भो गृहं द्विजः तत्र पश्यत् प्रतेहारं महादेव समं बले पूजितं सेन्द्रकैर्देवैर्महादेव दिदृक्षुभिः इति सौरपुराणे देवैः कृता अग्नेस्तुतिः।